मित्राणि नमः संस्कृताय सुप्रभातं सम्प्रति वार्ताः श्रूयन्ताम्। संस्कृताभिवर्धनाय सहयोगः मारीशस् भारतस्य विदेशांग सचिवः डॉक्टर जयशंकरः सम्प्रति बांग्लादेशस्य प्रवासे विद्यते। तत्र सः मंगलवासरे पोर्ट लुईस नगरे मारीशस् देशस्य प्रधानिना प्रविन्द कुमार जुग्राथेन सह अमेलि। जयशंकरः जुग्राथाय भारतस्य प्रधानिना नरेंद्र मोदेः आत्मीय शुभाशयान् प्रापयत्। द्विपक्षीय वार्तालाप समये संस्कृत भाषायाः तत्वशास्त्रस्य च अध्ययन बलवर्धनाय भारतीय सांस्कृतिक संबंध परिषदः नवीकरण विचारं भारत मारिशस् देशयोः मध्ये निरंतर भागीदायित्व विषयं तस्य विस्तरण विचारं च उभौ नायकौ अचर्चयताम्। भारत मारिशस् देशयोः सहयोगस्य बलवर्धनम् अहम् उत्सुकतया अवलोकमानः अस्मि इति डॉक्टर जयशंकरः कथयत्। उभौ नायकौ मिलित्वा नैक समुदाय योजनाः उदजीघटताम्। बाह्याकाशकारस्य सह सम्बन्धः पाठ्यक्रम संशोधनाय राष्ट्रीय संस्कृत संस्थान अथवा राष्ट्रीय संस्थानाम् अभिवृद्धेः च चर्चापथम् अनीयन्ताम्। एवमेव भारतीय सागरोत्तर नागरिकेभ्यः विज्ञान पत्राणि सचिवः अददात्। श्रोताराग्रे सरामः। चत्वारो योधाः हुतात्मानः जम्मू काश्मीरस्य डोडा मंडले उग्रैषः प्रवृत्ते तीव्रे कार्याचरणे कैप्टन संयोज्य चत्वारः योधाः हुतात्मानः संजाताः। कैप्टन ब्रजेश थापा, डी राजेश विजेंद्र अजय सिंहश्च बलिभूताः। सप्ताहत्रये डोडा मंडले प्रवृत्तं तृतीयम् उग्राणाम् आक्रमणम् एतत्। अरण्ये उग्राः सन्ति इति निश्चयरूपेण ज्ञात्वा डोडातः 55 किलोमीटर दूरस्य देश अरण्यप्रदेशस्य धरिगोटे उदार वागी प्रदेशे सेना जम्मू काश्मीर आरक्षकाश्च कार्याचरणम् अकुर्वन्। तदा उग्र सैनिकमध्ये गुल्कास्त्र संघर्ष समजने ततः उग्राः घोरारण्ये पलायितुं प्रवृत्ताः। सैनिकपञ्चकं तान् आक्रान्तुं दुर्गमारण्ये अनुवशरत्। तदा उग्राः झटिति गोलकास्त्र प्रयोगं प्रारभन्त। तदा पंचयोधाः तीव्रं व्रणिताः। चिकित्सालये नीतेषु तेषु चत्वारः मृताः इति ज्ञायते। अपरः चिकित्सायां वर्तते। श्रोताराग्रे निर्वाचन आयोगेन प्रत्याह्वानं नवदेहली विद्युन्मान मतयंत्राणि परिवर्तितानि इति आरोपं कृतवद्भ्यः विविधपक्षाणाम् अभ्यर्थिभ्यो श्रेष्ठं मतदानयन्त्रं परीक्षितुं निर्वाचन आयोगः अवकाशं प्रादात्। अतः इतः परं द्वितीयं तृतीयं वा स्थानं प्राप्तवान् अभ्यर्थी आयोगेन सूच्यमानं शुल्कं पूरयित्वा स्वेन स्पर्धितस्य लोकसभायाः विधानसभा क्षेत्रस्य यत्किमपि मतयन्त्रं चित्वा परीक्षितुं शक्नोति। अत्र पुनश्च मतदान प्रहसनाय अवकाशः कल्प्यते। परं प्रवृत्तस्य मतदानस्य सन्तुलनं कर्तुं न शक्यते। मतदानस्य प्रहसनं कृत्वा स्वेन सूचितानि मतानि केन स्वीकृतानि स्वीकृताभ्यर्थी कृते एव मतानि वीवीपैट मध्ये मुद्रितानि वेति परीक्षां कर्तुम् अभ्यर्थिनो प्रभवन्ति। फलितांश प्रकटनानन्तरं सप्ताहाभ्यन्तरे परीक्षायै आवेदनं कुर्युः। सद्यः प्रचलितस्य लोकसभा निर्वाचनस्य ईवीएम परीक्षार्थं जुलाई 9-10 दिनाङ्कतः अवकाशः कल्पितः। श्रोतारः प्रियबन्धवश्च अग्रे पश्यामः शृण्मः नूतनं वार्ता। आद्या ड्रग्स सहायवाणी 33+9 नवदेहली मादक वस्तूनि निग्रहणाय केंद्र सर्वकारः 9-33 संख्यया प्रत्येकं सहायवाणीम् आरभत। गुरुवासरे केंद्र गृह सचिव अमित शाह वर्यः
एतत् लोकाय अर्पयति। ड्रग्स विषये आरोपान् प्राप्त विषयान् एतां संख्यां सूचयितुं नागरिकाः प्रभवन्ति। संख्या इयम् आदिनं कार्यरता वर्तते। अत्र विषयसूचकादीनां नामधेयं सुगुप्तं क्रियते। तेन सह info ncb मेन्स @government in विद्युन्मान संकेतम् ncb मेन्स gov.in जालमाध्यमोऽपि कार्यं निर्वक्ष्यतः। सार्वजनिक यं कमपि मादकवस्तु विक्रयणं क्रयणं वितरणम् इत्यादिषु विषयेषु आरोपं कर्तुं शक्ष्यन्ति। प्रियश्रोतारः बन्धवश्च, नूतनां वार्ताम् अग्रे पठामः, शृणुमः। ओलिम्पिक्स क्रीडालुभ्यः शुभाशयाः। नवदेहली प्यारिस् ओलिम्पिक्स मध्ये भागं त्रीन् भारतस्य क्रीडापटून् विराट कोहली शुभाशयान् व्यतरत्। भवतां क्रीडा साधनया भारतस्य नामधेयं विश्वे प्रसरतु इति सामाजिकान्तर्जाल माध्यमे सन्देशं प्राकटयत्। भारतं पूर्वम् आप्रपञ्चं क्रीडकानां गजानां देश इति पश्यन्ति स्म, परमिदानीं तदृश्यं परिवर्तितम्। इदानीं वयं विश्वस्य बृहत् प्रजाप्रभुत्वेन युताः विश्वतान्त्रिकस्थानम् इति आहूयमानम् अस्ति राष्ट्रम् इदम्। वयं मल्लकन्दुकक्रीडया चलच्चित्ररङ्गद्वारा विश्वे परिचयं प्राप्नुवन्तः। इदानीं वयम् ओलिम्पिक्स् दिशि न्यस्तदृष्टयः। अस्माकं राष्ट्रस्य क्रीडालवः अत्यधिकसंख्यया स्वर्ण रजत कांस्य पदकानि प्राप्नुवन्तु। शतकोटि भारतीयानां शुभाशया एतेषाम् उपरि वर्तते। वयं भवतां साधनाः प्रदर्शन चातुर्यं द्रष्टुम् उत्सुकाः इति असूचयत्। छुरिका प्रहारः। प्यारिस् फ्रांस देशस्य भयोत्पादना निग्रह दलस्य एकस्य सैनिकस्य उपरि छुरिका प्रहारः समजनि इति सर्वकारीयारक्षकाः अभणन्। जुलै मासस्य 15 दिनाङ्के सायं प्यारिस् नगरस्य केन्द्रभागे लोहपथयानस्थाने सैनिकस्य उपरि छुरिकया प्रहारः क्रियत इति अधिकारिणः अकथयन्। एषः प्यारिस् नगरे ओलिम्पिक्स् विश्वस्तरीय क्रीडाकूटस्य उद्घाटन समारम्भः अग्रिमसप्ताहे एव भविता। अतः इयं घटना जनेषु आतङ्कं जनयत्। प्यारिस् नगरे यदा सैनिकः भद्रतापथ सञ्चलने अवर्तत तदा कश्चन छुरिकाधारी हठात् तस्योपरि छुरिकया प्राहरत्। परं सैनिकस्य स्थितिः अधुना गभीरा तु नास्ति, अपराधी बद्धः अस्ति इति आन्तरिकसचिवः गेराल्ड डार्मिनियः सन्देशम् अददात्। अधुना फ्रांस देशे भयोत्पादनं विरुध्य कार्याचरणं क्रियमाणमस्ति। तदर्थमेव सैनिक समूहः नियोजितः वर्तते। 25-2000 वत्सरात् आरभ्य भयोत्पादना निग्रह दलं कार्यं कुर्वन् अस्ति। प्रिय श्रोतारः बन्धवश्च, अग्रे नूतनां वार्ताम् अभ्यनन्दत्। नवदेहली नेपाल देशे नूतन प्रधानी रूपेण केपी शर्मा ओली अधिकारं स्व्यकार्षीत्। अतः भारतस्य प्रधानमन्त्री नरेन्द्र मोदी तम् अभ्यनन्दत्। भारत नेपाल देशयोः मध्ये स्नेहस्य बन्धं बलिष्ठं कर्तुम् अवकाशः लब्धः। तद्दिशि लाभदायक द्विपक्षीय सहकारं विस्तरितुं निकटवर्ती रूपेण कार्यकरणाय उत्सुकतया अवलोकमानः अस्मि इति मोदेः सन्देशे अवादि। एवमेव नेपाल देशे नूतन विदेशांग सचिव रूपेण स्वीकृताधिकारं अर्जु राणा देववर्यं भारतस्य विदेशांग सचिव डॉक्टर जयशंकर अभ्यनन्दत्। भारत नेपाल देशयोः बहुमुखी भागदायित्व वर्धनाय कार्यं कुर्मः इति सः अकथयत्। नेक्स्ट अग्रे सरामः नूतनं वार्ता। प्रवासः क्रियते लंडन ब्रिटेन देशस्य राजा तृतीय चार्ल्स पत्न्या राज्ञ्या क्यामिल्लया सह ऑस्ट्रेलिया देशस्य प्रवासं करिष्यति। अक्टोबर मासे प्रवासः निर्दिष्टः। तत्र सः कॉमनवेल्थ संघटनायाः मुख्यस्थानां सभायां भागं वक्ष्यति। बंकिंगमराज गृहस्य प्रकटने असो विचारः भानुवासरे प्रोक्तः। सिंहासनारोहण समनन्तरं 75 वर्ष वयसः राज्ञः एषः प्रथम प्रवासः वर्तते, यतः चार्ल्स ब्रिटेन देशेन सह ऑस्ट्रेलिया न्यूजीलैंड केनडा सहितानां 14 देशानामपि मुख्यस्थो वर्तते। परं तस्य पात्रं विद्युक्तं
एव अस्ति। प्रिय मित्राणि श्रोतारः, अद्यतनीय वार्ताः सर्वाः अत्रैव समाप्यन्ते। मिलामः पुनः अभिनववार्ताभिः सह श्वः। तावत् मङ्गलं भवतु। जयतु संस्कृतं, जयतु भारतं। नमो नमः।